दशकं 38 श्रीकृष्णावतारः। आनन्दरूप भगवन् अयि तेऽवतारे प्राप्ते प्रदीप्त भवदङ्गनिरीयमाणैः कान्तिर्व्रजैरिव गणागणमण्डलैर्ध्याम् आवृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतोयैः आशासिताप्सि विवशेषु च सज्जनेषु नैशाकरोदयविधौ निशिमध्यमाभ्यां क्लेशापहस्त्रिजगतां त्वमिहा विरासीः बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्कारिवारि जगदा परिभासितेन मेघासितेन परिलेसितसूतिगेः वक्षस्थली सुखनिलीनविलासि लक्ष्मी मन्दाक्षलक्षितकटाक्षविमोक्षभेदैः तन्मन्दिरस्य कलकं सकृताम् अलक्ष्मीम् उन्मार्जयन्निव विरेजितवासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदाद्रः तुष्टावदुष्टिमकरन्दरसम्भवन्तम् देव प्रसीद परपूरुषतापवल्ली निर्लूनदात्र समनेत्र कलाविलासिन् खेदान् अपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन चिरं नुतो भूः मात्रा च नेत्रसलिलाश्रितगात्रवल्या स्तोत्रैरभिष्टुतगुण करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरा ददितमानुषबालवेषं त्वत्प्रेरितस्तदनुतनन्दतनूजया ते व्यत्यासम् आरचयितुं सहि शूरसूनुः त्वां हस्तयोरदितचित्तविदार्यमार्यैः अम्बोरुहस्तकलहंसकिशोररम्यं जाता तदा पशुपसद्मनियोगनिद्रा निद्राविमुद्रितम् अथाकृतपौरलोकं त्वत्प्रेरणात् किमिव चित्रम् अचेतनैर्यत् द्वारैः स्वयं व्यगटिसङ्घटितैः सुगाढं शेषेण भूरिपणवारितवारिणाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमप्रतस्थे सोऽयं त्वमीश मम नाशय रोगवेगान् श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।